व्याख्या मुद्रां करसरसिजये पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इत आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलसंस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। पूर्वदिने हलन्त्यम् इति सूत्रे कीदृशः विचारः भाष्ये समागतः तद्विषये चिन्तनं विहितम्। अद्य प्रौढमनोरमायां भगवता भट्टोजीदीक्षितेन कीदृशः विचारः विहितः तदुच्यते। यथा भवन्तः सिद्धान्तकौमुद्यां पठन्ति यत् तत्र हलन्त्यम् इति सूत्रं पूर्वमुक्तं वर्तते, अनन्तरम् आदिरन्तेन सहेत इति सूत्रम्, अनन्तरं च द्वितीयं हलन्त्यं। प्रथमं यत् हलन्त्यं तस्य अर्थः हलिसूत्रे अन्त्यमिति स्यात् इति लिखितमस्ति। द्वितीयस्य हलन्त्यम् इत्यस्य उद्देश्यन्त्यं हलि स्यात् इति सूत्रार्थः तस्य विहितः। यथा पूर्वम् अपि अयं विचारः समागतः यत् अन्योन्याश्रयदोषः कीदृशः भवति, तस्य अन्योन्याश्रयदोषस्य निवृत्तये भगवता भाष्यकारेण तत्र नियमत्रयं स्वीकृतं। तत्र पूर्वं यः नियमः तैः स्वीकृतः सः यथा भवन्तः ह्यः पठितवन्तः यत् तत्र उक्तमस्ति सिद्धं तु लकार निर्देशात्, अर्थात तत्र सूत्रे लकारस्य निर्देशः करणीयः। अनन्तरम् एकशेष निर्देशात् वा इति उक्तं वर्तते। नियमद्वयमेव उक्तमस्ति। आवृत्त्या अन्योन्याश्रयदोषस्य शमनं करणीयम् इति भाष्ये कुत्रापि नोक्तं, यथा पूर्वमपि अस्माभिः प्रतिपादितमासीत्। एकशेष निर्देशात् वा इत्यस्यैव फलितार्थः आवृत्तिः इति वक्तुं शक्यते। भाष्यकारः तत्र एकशेष निर्देशात् वा सिद्धम् इति वदति। एतस्य तात्पर्यं कैयटः भिन्नरूपेण उपस्थापितवान्, किन्तु नागेशभट्टः तत्र कथयति एकशेषस्य तत्र सविवक्षायाम् एकशेषः शास्त्रीयः न भवति इति कृत्वा अत्र एकशेषशब्दः तन्त्रपरः। अत्र हलन्त्यमि तन्त्रेण उच्चार्यते। अत्र उच्चारणं तन्त्रेण बोधः आवृत्त्या एव रूपेण तस्य समाधानं तथा कृतमस्ति। भट्टोजीदीक्षितः हलन्त्यम् इत्यस्य आवृत्तिमेव मन्यते। सः कथयति यत् तन्त्रेण उच्चारणेपि तत्र बोधावस्थायाम् आवृत्तिस्तु भवत्येव। फलतः उच्चारणमपि पृथक् भवतु, तस्य अर्थोऽपि पृथक् भवतु। अनया रीत्या तथा समाधानं भवितुमर्हति इति विचार्य तत्र सूत्रावृत्तिं तं परिहरति एवं रूपेण दत्तमस्ति। अत्र
आवर्तितं यद् हलन्त्यं सूत्रं वर्तते यस्य हलिसूत्रे अन्त्यमिति स्यात् इत्यत्र पूर्वं पदार्थ विषये चिंता बहुत इतस्तावत् अत्र हलन्त्यम इति पदम समस्तं वा वर्तते असमस्तं वा वर्तते इति विचारः अत्र संजातः। तत्र हलिसूत्रे अन्त्यमिति स्यात् इति यत् सूत्रम् इत्यर्थकं यत् सूत्रं हलन्त्यमिति तत्र पूर्वम् अत्र दत्तम्। अत्र हलि अन्त्यं हलन्त्यम् इत्येवं सप्तमी समासः कदाचित् भवितुमर्हति। हलि अन्त्यं हलि इति सूत्रे यत् अन्त्यं तत् इति भवति। हलि सूत्रे विद्यमानम्। अत्र सप्तमी समासः भवितुमर्हति वा न वा भवितुमर्हति इत्यत्र विचारः भवति पूर्वम्। परन्तु इत्यतः प्राक् अत्र हलि इति पदस्य अन्त्यपदेन सामर्थ्यम् अस्ति न। यतोहि समर्था पदविधि इति सूत्रस्य अखिलेष्वपि समास नियामक सूत्रेषु विधायक सूत्रेषु तत्र प्रवृत्तिर्भवति। समाद्धेतो अत्र समर्थे सत्येव समासः चेदत्र सामर्थ्यमस्ति तर्हि समासः। अत्र हलि अन्त्यं हलन्त्यम् इत्युच्यते तर्हि हलि इति पदस्य हलि इत्यत्र सप्तमी अधिकरण सप्तमी वर्तते। क्रियाजनकत्वं कारकत्वं क्रियान्वित्वं वा कारकत्वम् इति रीत्या हलिति अधिकरण पदस्य अन्वयः क्रियायां भवति न तु अन्वयपदेन अन्त्यपदेन। तो अन्त्यपदेन अन्वयाभावात् तत्र सामर्थ्याभावः फलतः समासः न भवितुमर्हति कस्यचित् प्रश्नः। एतस्य समाधानं वर्तते यत्र कुत्रापि अधिकरणं वर्तते तत् साक्षात् तस्य क्रियायाम् अन्वयः न भवितुमर्हति। कर्तृकर्मद्वारैव अन्वयः भवति। अतः कर्तृकर्मद्वारा यः अन्वयः सः नान्तरीयकतया तत्र स्वीक्रियते। येन विना यत् अनुत्पन्नं तत्तस्य नान्तरीयकम्। अत्र क्रिया अन्वये नान्तरीयकतया कर्मपदं वा प्रविष्टं वर्तते। अतएव अत्र शब्दरत्ने तत्र भवता हरिदीक्षितेन उक्तम् अधिकरणकारकस्य कर्तृद्वन्द्वय द्वारा क्रिया अन्वयात् अस्ति सामर्थ्यम् इति भावः। अनया रीत्यत्र सामर्थ्यं भवति। किन्तु समासः कथं स्यात्? अत्र लिखितं सप्तमी इति योग विभागात् समासः। किन्तु कस्मिन् सूत्रे योग विभागः करणीयः कस्मिन् सूत्रे योग विभागः न करणीयः इत्यत्र कस्यचित् व्याख्यातुः इच्छा तत्र प्रमाणत्वेन न गृह्यते। अपितु भगवता भाष्यकारेण यादृशः विचारः तत्सूत्रे विहितः तदनुसारेणैव तत्सूत्रस्य व्याख्यानं कर्तुं शक्यते। तद्भिन्नतया न वक्तुं शक्यते। तस्य कारणम् इदमस्ति यत् तस्य सूत्रस्य व्याख्यानविषये किम् आवश्यकं वर्तते किञ्च न वर्तते इति विषये सामान्यः जनः न वक्तुमर्हति। भाष्यकारस्तु तत्र लक्ष्यैकचक्षुष्कः लक्ष्यं दृष्ट्वैव जानाति एतस्य व्याख्यानं कथं करणीयं कथं वा न करणीयं। तथैव सूत्रविषयेपि सः सम्यक् जानाति इति कृत्वा सूत्रे यादृशं व्याख्यानं आवश्यकं तत्सर्वं प्रस्तौति भाष्यकारः। फलतः भाष्ये सप्तमी सौण्डैः इत्यत्र सप्तमी योग विभागस्य
अप्रदर्शनात् अत्र सप्तमी योग विभागः न कर्तुं शक्यते। तर्हि अत्र कथं समासः स्यात्? तदर्थं तत्र भट्टोजिदीक्षेण उक्तं सुप्सुपा इति वा समासः, अर्थात यत्र योग विभागेन क्वचित् समासस्य स्थितिर्न भवितुमर्हति, योग विभागस्य तत्र सूत्रे अभावात् तत्र सर्वत्र सः सुपा इत्यत्र सुपा इति योग विभागेन समासः भवति। किन्तु सुप्सुपा इति योग विभागस्य आश्रयणं तत्रैव क्रियते समास विधानाय। यदा कश्चन अन्यः उपायः न भवति सति अन्यस्मिन् उपाये सुप्सुपा इति योग विभागस्य आश्रयणं न क्रियते इति विचार्यैव पुनः भट्टोजिदीक्षेण उक्तं यद्वा षष्ठी तत्पुरुषोऽयम्, अथवा अत्र षष्ठी तत्पुरुषः समासः हलः अन्त्यं हलन्त्यम् इति भवति। अत्र प्रश्नः भवति यदा हलः अन्त्यं हलन्त्यम् इत्येव विग्रहः क्रियते तर्हि अत्र हलः इत्यत्र या षष्ठी वर्तते तत्र षष्ठी स्थाने योगा इति सूत्रेण अत्र स्थाने इत्यस्य सम्बन्धः स्यात्। हलः स्थाने यत् अन्त्यं तत् इति भवति इत्यस्य अर्थः स्यात्। तर्हि कथम् एतस्य पारणं भवितुमर्हति? एतस्य विषये तत्र हरिदीक्षितेन उक्तं यत् यत्र षष्ठी अनिर्धारिता भवति तत्रैव षष्ठी स्थाने योगा इति सूत्रं प्रवर्तते। अनिर्धारित षष्ठी अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या इत्यस्य सूत्रस्य अर्थः। यदा उदुब्धाया गोहा इत्यत्र अत्र उब्धायाः इति पदस्य सत्त्वात् गोहा इत्यत्र या षष्ठी सा अवयवभाव निरूपित षष्ठी स्वीक्रियते। तथैव अत्र सूत्रेपि अन्त्यम् इति पदम् अवयववाचि पदं वर्तते। फलतः अत्र हलः इत्यत्र या षष्ठी सा अवयवभाव संबंध निर्धारिता षष्ठी वर्तते। फलतः निर्धारित संबंध विशेषा षष्ठी अत्र नास्ति, अपितु निर्धारित संबंध विशेषा षष्ठी वर्तते। अतः अत्र षष्ठी स्थाने योगे सूत्रस्य प्रवृत्तिर्न भवति। अथवा तत्र एकः अपरोप नियमः गुणानां च परार्थत्वात् असंबन्धः समत्वात् नये भिक्षुकः भिक्षुकान्तरं याचितुम् अर्हति सत्यन्यस्मिन् अभिक्षुके इति भगवता भाष्यकारेण इति अयं नियमः लौकिकः नियमः प्रदर्शितः। अत्र हलन्त्यम् इति पदम् इति संज्ञा बोधकम्। अत्र इदमपि पदं तत्र अप्रधानं, यतोहि व्याकरणशास्त्रे प्रधानत्वं विधि सूत्राणां वर्तते। अन्यानि यानि सूत्राणि तानि सानि तानि सर्वाणि विधिशास्त्रोपकारकाणि सन्ति इति कृत्वा प्रधानभूतानि सन्ति। गुणानाम् अप्रधानानां तत्र परार्थत्वात् विधिसूत्रार्थत्वात् परस्परं तत्र असम्बन्धः, अर्थात् कस्यचित् अप्रधानस्य सूत्रस्य निर्णयाय तत्र अपरम् अप्रधानं सूत्रं तत्र न प्रवर्तते। फलतः हलन्त्यम् इति सूत्रस्य विषये षष्ठी स्थाने इति सूत्रस्य प्रवृत्तिरेव न स्यात्। अतएव अत्र लिखितं गुणानां च परार्थन्यायेन वा अप्रवृत्तिम् इति बोध्यम्। अत्र भाष्यकारः यत् उक्तवान् यत् हल च इत्येव तत्र समासः स्यात्। नहीं, अत्र लकारश्चेत् वक्तव्यं। तत्र भाष्ये उक्तं सिद्धं तु लकार निर्देशात् सिद्धमेतत् कथं लकार निर्देशः कर्तव्यः हलन्तम् इति संज्ञं भवति लकारश्च इति भाष्य विषये तत्र कैयटः समाहितवान्। तत्र यस्य चर्चा पूर्वं कृता वर्तते। पूर्वं लकारस्य इति संज्ञा विधेया तेन हल इति प्रत्याहार उपपद्यते। तत्र हल च ल च इति समाहारं कृत्वा संयोगान्त श्लोप इति लकारः लुप्यते। एवं रूपेण तत्र कैयटः समाहितवान्। तस्मिन् एव विषये अत्र उच्यते हल इत्येकदेशस्यैव तन्त्रावृत्त्येकशेषान्यतमस्तु।
अत्र हल इत्यत्रैव तन्त्रः स्वीक्रियते, आवृत्तिः स्वीक्रियते, एक्शेषो वा स्वीक्रियते। तत्र प्रथमं यत् हल पदं तत्र हस्य ल इति तस्य व्याख्यानं क्रियते, तत्र सामीप्यं षष्ठ्यर्थः एवं रूपेण तत्र कृतं वर्तते। किन्तु सामीप्यं षष्ठ्यर्थः कुत्रापि प्रसिद्धः नास्ति इति कृत्वा सः पक्षात् त्यक्तः। तत्र भाष्ये 100 षष्ठ्यर्थः इत्युक्तं वर्तते। तत्रापि 100 संख्याकेषु षष्ठ्यर्थेष्वपि सामीप्यं नास्ति इति कृत्वा तत्र सामीप्यं षष्ठ्यर्थः न भवितुमर्हति। फलतः अयं विचारः त्यक्तः। तत्रैव यद्वा मासु तन्त्रादि अस्तु समाहारद्वन्द्वः हल चल चेत्, हल चल इति तत्र समाहारद्वन्द्वविषये चिन्तनं कृतम्। अत्र लकारसंयोगान्तलोपः, लकारसंयोगान्तस्य इति लोपः स्यात् इत्यस्य समाधानं तत्र स्वयमेव नागेशेन तत्र कृतम्। अत्रापि हरिदीक्षितः तथैव अत्र समाहितवान् यत् अत्र यद्यपि अत्र यः स्वयमेव अत्र किं नाम स्वयमेव अत्र भट्टोजिष्ठा एव समादधाति आद्य समासस्य क्लिष्टत्वात्। आद्य अर्थात् तत्र तत्र हस्य तत्र सुप्सुपा इति वा समासः इत्यनेन तस्य क्लिष्टता का वर्तते तस्मिन् विषये। तत्र समासः यः हस्य ल इति समासः तत्र विहितः वर्तते षष्ठी समासविषये, तत्र सामीप्यं षष्ठ्यर्थः इति यत् कथनं वर्तते तत् क्लिष्टकं यतोहि तत्र समीपः षष्ठ्यर्थः न कदाचित् भवितुमर्हति। न हि ब्राह्मणकम्बलः इत्यादौ ब्राह्मण समीपवर्ती अन्यदीयः कम्बलः प्रतीयते एवं रूपेण तत्र व्यवहारः दत्तः। अर्थात् ब्राह्मणस्य कम्बलः ब्राह्मणकम्बलः इत्युक्ते तत्र स्वस्वामिभाव एव सम्बन्धः तत्र रक्षते। सामीप्य ब्राह्मण समीपवर्ती अन्यदीयः कम्बलः इति तत्र न क्रियते। एवमेव तस्य चित्रकूटशब्दात् चित्रागावः सन्ति अस्य इति विषयेपि अत्र चित्रकूटशब्दात् यत्र बहुव्रीहि समासः भवति तत्रापि अत्र चित्रगवीणां समीपः अन्यदीयः कम्बलः न अन्यदीयः तत्र कश्चन न प्रतीयते। तत्रापि समीवर्ती वृक्षादेन प्रतीयते इत्युक्तं वर्तते चेत् इत्थं क्रियते। यतोहि तत्र अस्तेर्भू इत्यत्र अस्तेर् इत्यत्र समीपे अनन्तरे वा अत्र भूः कथं तस्य ग्रहणं स्यात् तद्रीत्या अनन्तरित्यनेन समासं विधाय अनन्तरं तत्र गावो सन्ति अनन्तराः एवं रूपेण तत्र समासं विधाय तत्र समासः करणीयः। तदा उच्यते एवं भूतः अपि समासः न कर्तुं शक्यते अनभिधानात्। तादृशस्य समासस्य विधानं कुत्रापि न दृष्टं वर्तते। अतः अनविधानात् इति न भवितुमर्हति। स्पष्टम् आकरे नाम भाष्ये अत्र तथा समाहितं वर्तते। किं बहुना ब्राह्मणस्य कम्बलः चित्रागावः अस्य इति व्यस्तप्रयोगोऽपि तत्राविष्टः। समासस्य तु कल्पनैव नास्ति, व्यस्तप्रयोगोऽपि तादृशः नवति। ब्राह्मणस्य कम्बलः इति कथनेन ब्राह्मणसंवृत्तः नदीयः कम्बलः इत्यस्य प्रतीतिर्न भवति। एवं चित्रागावो अस्य इत्युक्ते तत्र कस्यचित् व्यक्तिविशेषस्यैव ज्ञानं भवति, वृक्षादेर्ज्ञानं न भवति। समीपवर्तिनः कस्यचित् वृक्षस्य तत्र ज्ञानो न भवति। एवं रूपेण व्यस्तप्रयोगोऽपि तत्र अनिष्टः। अनिष्टः नाम तत्र तस्य अर्थविशेषस्य प्रतिपादनसामर्थ्याभावात् तत्र अतएव अनिष्टत्वं वर्तते।
द्वितीयः यः हल् च लौ च इति हल् अनन्तरं लकारस्य च संयोगान्तस्य लोपः इति लोपः कृतः इति कैयटः यथा व्याख्यातवान् अत्र एतस्यापि खण्डनं भट्टोजिदीक्षितः विकपि ददाति। द्वितीयेऽपि संयोगान्तलोपः दुर्लभः यणः प्रतिषेधारम्भात् यदा अर्थात् यणः प्रतिषेधो वाच्य इति तस्माशः भवति तेन तत्र निषेधः भवति चेत् तत्र यणः प्रतिषेधो वाच्य इत्यस्य प्रत्याख्यानं स्वीक्रियते। तदा झलोझलि इति सूत्रात् झलः इत्यस्य अनुवृत्तिर्भवति। फलतः अत्र संयोगान्तं यज्झलन्तं तस्य इत्स्या तदन्तस्य इत्स्या इत्युच्यते। तदा झल प्रत्याहारे लकारस्य अभावात् अप्रवेशात् अत्र संयोगान्तलोपः कथमपि लकारस्य न भवितुमर्हति। अत्र एतस्मिन् विषये पुनः अपि चिन्त्यते किंच पदार्थबोधं विना वाक्यार्थबोधासंभवेन फल प्रत्याहार सिद्धे प्राग एतत् सूत्रार्थाबोधे प्रसक्ते तदुद्धारार्थोऽयं यत्नः। तात्पर्यं किं? यत्र सह विवक्षा भवति तत्रैव द्वन्द्वः भवति। हल च ल च इति यदा द्वन्द्वः क्रियते तदा हल प्रत्याहारस्य ज्ञानाभावः हल पदार्थ ज्ञानस्य अभावात् अत्र सह विवक्षैव न स्यात्। सह विवक्षायाः अभावात् द्वन्द्वः एव न स्यात्। अतः पदार्थं बोधन वाक्यार्थ बोधासमवेन हल प्रत्याहार सिद्धे प्राक् एतत् सूत्रार्थ अबोधे प्रसक्ते। एतत् सूत्रार्थ नाम हलन्त्यमिति सूत्रार्थ बोधस्य अप्राप्ते तत्र इस संज्ञायाः ज्ञानाभावात् आदिरन्तेन सूत्रस्य ज्ञानं न स्यात्। आदिरन्तेन सहेतैः सूत्रस्य ज्ञानं न स्यादा भवति। तदा हल प्रत्याहारस्य ज्ञानं न भवति। हल प्रत्याहारस्य ज्ञानस्य अभावात् अत्र द्वन्द्वः न भवितुमर्हति सयुक्षा। अतः हल पदार्थ ज्ञानं भवेत् इति धियैव अत्र सूत्रावृत्ति रूपः यः यत्नः सः अत्र स्वीक्रियते। अस्यां च अवस्थायां फल शब्दार्थ अप्रसिद्धौ द्वन्द्व एव दुर्लभः सह विवक्षायाः असंभवात् एवं रूपेण अत्र उक्तम्। यतो हि सह विवक्षा यत्र भवति तत्रैव द्वन्द्वः भवति। अत्र सह विवक्षायाः अभावः अतएव द्वन्द्वाभावः। फलतः अत्र द्वन्द्वः न भवितुमर्हति। द्वन्द्वाभावात् अत्र एतस्य असिद्धिः। तस्माद् यथोक्तमेव न्याय्यम्। फलतः अत्र सूत्रावृत्तिरेव करणीयः अन्यत् समाधानं नास्ति। इत्थं भट्टोजिदीक्षितः स्वमतेन सूत्रावृत्तिमेव समाश्रयति। यद्यपि यथा पूर्वमस्माभिः आसीत् सूत्रस्य आवृत्ति विषये भाष्ये न किमपि उक्तम्। न च तस्य निषेधः कृतः न च तस्य विषये विवेचनं कृतं वर्तते। किन्तु ये व्याख्यातारः ते स्वमतेनापि भाष्ये अनुक्तस्य किन्तु भाष्यानुसारिणः व्याख्यानस्य आश्रयणं ते कुर्वन्ति। तथैव भट्टोजिदीक्षितेन कृतं। फलतः आवृत्तिरपि तत्र भाष्य विरुद्ध व्याख्यानं नास्ति। तस्मात् हेतुः आवृत्ति इत्यपि स्वीकर्तुं शक्यते। यद्यपि अत्र स्वयं भाष्यकारेण अथ च काशिकावृत्ति इति ग्रन्थेपि अत्र तन्त्रस्य व्यासरण हस्य ल हल इति द्वितीयम् अत्र हलग्रहणं तन्त्रेण उपात्तं द्रष्टव्यं। तेन प्रत्याहार पाठे हल इत्यत्र लकारस्य संज्ञा क्रियते तथा सति हलन्त्यम् इत्यत्र प्रत्याहारे नेतराश्रय दोषो नेतरेतराश्रय दोषो भवति इत्युक्तं वर्तते। अत्रापि यः पदमञ्जरीकारः हरदत्तः सोऽपि तथैव वदति। स कथयति साधारणं भवेत् तन्त्रम्
यथा तुल्यकक्षरो भुञ्जानयोः प्रदीपः सचेः प्रयत्न विशेषः यथा श्वेतो धावति साधारणेन एकेनैव प्रयत्नेन द्वयोः वाक्योः उच्चरितयोः फलं संपद्यते तथा इहापि एकेन तन्त्रेण प्रबलेन द्वितीयं हल उपात्तं परिगृहीतं वेदितव्यम् एवं रूपेण तत्र हरदत्तोऽपि तथैव तन्त्रस्यैव समर्थनं विदधाति तथैव न्यासकारः जिनेन्द्रबुद्धिरपि तथैव वदति प्रदीपस्सु प्रज्वलितः बहूनां छात्राणाम् उपकारं करोति इह तु प्रयत्न विशेषात् तंत्र शब्देन विवक्षा तेन तंत्रेण द्वितीयम् अत्र हल ग्रहणम् उपात्तं परिगृहीतं वेदितव्यम् यथा श्वेतो धावति इति एकेन प्रयत्नेन द्वे वाक्ये उच्चारिते भवता श्व इतः धावति श्वेतः धावति एवं रूपेण तथा यहापि एकेन प्रयत्नेन द्वौ हल शब्दौ उच्चरितौ इत्यभिप्रायः हस्य ला हल इति समीपि सामीप्य संबंधे षष्ठी इति रूपेण तथा व्याख्यातं किन्तु समीप षष्ठ्यर्थ विषये तत्र खण्डनं तथा तस्य विहितं वर्तते। अत्र नागेशभट्टस्य कः विचारः समागतः इत्यस्मिन् विषये विचार्यते। नागेशभट्टः अत्र वैषद्येन तत्र विचारयति हलन्त्यम् इति सूत्रे तो पृथक्तया पूर्वं प्रथमं हलन्त्यम् इति सूत्रस्य व्याख्यानं विदधाति अनन्तरम् आदिरन्तेन सहित इति सूत्रस्य व्याख्यानं विदधाति अनन्तरं च द्वितीयस्य हलन्त्यम् इत्यस्य विचारं विदधाति। अतः प्रथम हलन्त्यम् इति सूत्रे कीदृशः विचारः नागेशभट्टेन लघुशब्देन्दुरेशेखरे कृतः वर्तते तत् कथयामि। स्यादेतत् न विभक्तो इत्यादेः सार्थक्याय हलन्त्यम् इत्यस्य उपदेशे अन्त्यं हल इत्यर्थस्य आवश्यकत्वेन हलन्त्यम् आदिरन्त्येन इत्यनयोः परस्परापेक्षत्वेन अन्योन्याश्रयः स्यात् लकारे इति संज्ञाम् अबोधयित्वा हलाम् इति संज्ञाबोधनं पाणिनेः युक्तं न च हयवर इत्यादि आवृत्य शशर इत्यन्तं समुदायमुद्दिश्य हल इत्यनेन हल संज्ञात् विधेय इति वाच्यं तच्छूत्रावृत्तौ गौरवात्। अत्र पूर्वप्रश्नः अयमेव भवति उपदेशे अन्त्यं हलि स्यात् इत्यर्थकस्य सूत्रस्य का आवश्यकता। तस्य आवश्यकता विषये दत्तं न विभक्तौ कुस्मः इति सूत्रम्। न विभक्तौ कुस्मः इति सूत्रं हलन्त्यम् इति सूत्रस्य अनन्तरं पठितं वर्तते। तच्च इति संज्ञायाः निषेधकं सूत्रं वर्तते। तत्र विभक्तिस्थस्य सकारस्य तवर्गस्य तत्र मकारस्य च इति संज्ञायाः निषेधं विदधाति। नियमः भवति प्राप्तौ सत्यां निषेधः। यदा प्राप्तिरेव नास्ति तर्हि निषेधशास्त्रं किं कुर्यात्। अतः निषेधशास्त्रं व्यर्थं भवति। तस्य तत्र सार्थकता तदैव स्यात् यदा हलन्त्यम् इति सूत्रस्य अर्थः उपदेशे अन्त्यं हलि स्यात् इत्यर्थः भवेत्। यदा अयम् अर्थः तस्य सूत्रस्य क्रियते तदा हलपदस्य ज्ञानाभावात् तत्र अन्योन्याश्रयदोषः आपतति। तस्य समाधानं किं करणीयम् इत्युच्यते। अत्र यथा उक्तं वर्तते यदा अत्र हलन्त्यं सूत्रस्य आवृत्तिर्न भवेत् चेत् तर्हि अत्र हल इत्यस्य हलपदार्थस्य ज्ञानं न स्यात्। हलपदार्थज्ञानाभावात् तत्र हलन्त्यं सूत्रस्य वाक्यार्थबोधः न स्यात्। वाक्यार्थबोधाभावात् इत पदार्थस्य ज्ञानं न स्यात्। इत पदार्थज्ञानाभावात् आदिरन्तेन सूत्रस्य वाक्यार्थबोधः न स्यात्। आदिरन्तेन सूत्रस्य वाक्यार्थबोधाभावात् तेन हल पदार्थस्य ज्ञानं न स्यात्। एवं अन्योन्याश्रयदोषस्य आपत्तिर्भवति। तत्र अन्योन्याश्रयदोषस्य समाधानं कथं स्यात्। अतएव अत्र उच्यते हल इति ग्रहणेन हल प्रत्याहार बोधक सूत्राणां तत्र ज्ञानं भवति। यतोहि हल इति सूत्रं वर्तते चतुर्दशं सूत्रम्। अत्र
हैवरट लण यम गणनम झभय घटधस जब घटदश खप छठथ चटतौ कपय सशस एतानि सूत्राणि उद्दिश्य तत्र हल इति विधीयते चेत् इत्थम् अर्थः स्वीक्रियेत तर्हि हल नाम हल प्रत्याहार बोधक सूत्र घटक वर्णत्वम् इति संज्ञानं स्यात् तत्र लकारस्य सत्वात् तस्य संज्ञा स्यात् तत्र सर्वत्र अपि न भवतो तस्मात् सूत्रस्यापि अर्थबोधः स्यात् अथ च आदिरन्तस्य सूत्रस्यापि बोधः स्यात् न काचन तत्र विप्रतिपत्तिर्भवति तर्हि एवं भूतः तत्र उपायः कथं न चिन्तनीयः भवति इति प्रश्नः। एतस्मिन् विषये नागेशभट्टः प्रतिपादयति दशसूत्रावृत्तौ गौरवात् दशसूत्राणां चेदावृत्तिः भवति तर्हि वारद्वयं तेषां पाठस्य अतः गौरवम् एतं वर्तते। अतः अत्र कश्चन अन्यः एव उपायः चिन्तनीयः। द्वितीयः उपायः नागेशेन प्रदर्श्यते। अत्र सूत्रद्वयं यत् वर्तते देशजनासिकित् हलन्त्यम् तर्हि अन्योन्याश्रय दोषस्य परिहारः कथं स्यात् एतदर्थम् अत्र कश्चन योग विभागः क्रियते सूत्रद्वयमादाय तत्र त्रयः विभागः क्रियन्ते। प्रथमः उपदेशे इदन्त्यम् उपदेशे द्वितीयः विभागः भवति अच इति तृतीयः भागः भवति अनुनासिकः। उपदेशे यत् अन्त्यं तत् इद भवति इति प्रथमं सूत्रम्। एतस्य सर्वत्र प्रवृत्ति भवतु एतस्य सूत्रस्य। अपरं सूत्रं वर्तते अच इति उपदेशे यत् अच तत् इद भवति इति तस्य अर्थः जायते। तृतीयम् अनुनासिकः इति सूत्रं वर्तते योग विभागत्वेन तस्य अर्थः तत्र एतत् सूत्रं नियमयति अचश्चेदि तर्हि अनुनासिकस्यैव। एवं रीत्या यदा विचारः क्रियते तदा उपदेशेऽन्त्यम् इति सूत्रेण हलसूत्र घटकस्य लकारस्य इति संज्ञा स्यात् तेन प्रत्याहारः हल प्रत्याहारस्य बोधः स्यात्। फलतः अत्र न कश्चन दोषः भवति यतोहि यत्र हल पदार्थः तत्र समाश्रितः एव नास्ति अतः हल पदार्थ विषये चिन्तनमेव आवश्यकं न भवति। प्रथमेन योग विभागेन उपदेशे अन्त्यम् इति लकारस्य संज्ञा सत्वात् तत्र हलन्त्यम् इति सूत्रस्य वाक्यार्थबोधः स्यात्। अनन्तरम् अच् प्रत्याहार सिद्धिः स्यात्। अच् प्रत्याहार सिद्धौ सत्याम् अचित्यस्य ज्ञानं स्यात्। फलतः अत्र अनुनासिक इत्यस्य नियमेन अनुनासिकस्यैव अचः इति संज्ञा भवति अन्यस्य न भवति इति नियमः अत्र सिद्ध्यते। तर्हि न कश्चन दोषः। किन्तु अत्र किं सूत्रत्रयम् इति स्वीक्रियते सूत्रत्रयस्य विभागः भवति। अचि इति यत् वर्तते तत् अनन्त्यार्थम् यत् अच् तत्र आदौ वा भवेत् अन्ते वा भवेत् मध्ये वा भवेत् कुत्रापि चेत् अच् वर्तते अनुनासिका तस्य संज्ञा भवति। तृतीये अनुनासिका इति यः योग विभागः तृतीये अच् इत्यनुवृत्ति सामर्थ्यं तत्र अच् इत्यस्य अनुवृत्तिर्भवति। तर्हि अत्र नियमः भवति तर्हि अनुनासिक एव इति नियमाश्रयणात् अनुनासिकस्यैव अचः इति संज्ञा भवति अन्यस्य न भवति। एवं रीत्या रु इत्यादयः ये तत्र आदेशाः भवन्ति तत्र तद्घटकस्य उकारस्य अनुनासिकस्य इति संज्ञा भवति अन्यत्र न भवति। किन्तु अत्र एका विप्रतिपत्तिर्भवति यतोहि अत्र एकः नियमः वर्तते अनन्तरस्य विधिरभावः भवति प्रतिषेधो वा। फलतः एतस्याः
परिभाषायाः जागरूकत्वात् अत्र उपदेशे इदन्त्यम् इत्यस्य नियमनम् अच इत्येव योग विभागः कर्तुं शक्नोति अनन्तरस्य तत्सत्त्वात् न तु अनुनासिकः इति। तर्हि कथम् अनुनासिकः इति योग विभागः अत्र प्रथमस्य नियमनं कर्तुं शक्नुयात् इति अयं विचारः समागच्छति। तस्य विषये अत्र नागेशभट्टः प्रतिपादयति अनन्तरस्य इति न्यायं वादित्वा व्यवहितस्यापि तेन नियमः। अनन्तरस्य इति व्यवहितस्यापि तेन नियमः इति भवति, तस्य पाठं विदधाति। कथं मिदचोन्त्यात् परः इति ज्ञापकाच्च न विपरीतनियमः। विपरीतनियमः अपि न भवति। मित्योन्त्यात् परः इत्यस्य ज्ञापनात् इत्संज्ञा भवति चेत् अच एव इत्यपि नियमः न भवति। अन्यथा मित्योन्त्यात् परः इत्यत्र मित् इति कथनस्य असङ्गतिः स्यात्। इत्थं यदा स्वीक्रियते तर्हि अत्र लाभद्वयम्। कः प्रथमः लाभः? यत् हल ग्रहणं न करणीयं भवति। हल इत्यस्य ग्रहणस्य आवश्यकता एव नास्ति। द्वितीयः लाभः कः? अन्योन्याश्रय दोषोऽपि न भवति इति लाभद्वयस्य सत्त्वात् अत्र अयमेव उपायः कथं न चिन्त्यते इति प्रश्नः भवति। तत्र उच्यते न च पाणिनिसूत्रभेदे पारायणादौ अदृष्टहानिः। यदा एवं रूपेण योग विभागः क्रियते तर्हि पाणिनेः यानि सूत्राणि यया आनुपूर्व्या तानि उक्तानि सन्ति तस्य भङ्गापत्तेः सत्त्वात् अत्र पारायणादौ यत् अदृष्टं भवति तस्य हानिः स्यात्। कथम्? आनुपूर्व्यामेव तत्र अपूर्वत्वं तिष्ठति। तस्याः आनुपूर्व्याः तत्र भङ्गत्वात् तेषां पारायणे तत्र अदृष्टस्य उत्पत्तिर्न भवितुमर्हति। अतएव बहुषु स्थलेषु तथा कथितं भवति। तथा च तत्र तत्र भाष्यम् अपाणिनीयं तु भवति इति उक्तं वर्तते। अर्थात् तथा कल्पनं तु कर्तुं शक्यते, तेन लक्ष्यसिद्धिः अपि भवितुमर्हति, किन्तु तत्सूत्रम् अपाणिनीयं भवति। अर्थात् तत्र विहिता या आनुपूर्वी सा तस्याः भङ्गः स्यात् इति कथनस्य आशयः। अतः एतत् शोभनं नास्ति। यद्यपि कल्पमानः यः न्यासः सः लघुः अपि वर्तते, अतः अत्र दोषः नास्ति। तत्र कारणमित्थं वर्तते, एतस्मिन् विषये भाष्यकारः स्वयमेव उपसर्गात्तः इति सूत्रे कथितवान्। सः तत्र सूत्रे कथयति तत्र एवं तत्र प्रसङ्गः आगतः यद्यवर्णग्रहणम् अनुवर्ते तत् भावे दोषो भवति। एवं तर्हि वक्ष्यामि दो द्रो इति दो या आकारः तस्य अद्भवति, ततः अच उपसर्गात्तः इति अस्य इत्येव एवमपि सूत्रभेदः कृतो भवति इति तत्र विचारः भवति। यदा इत्थं क्रियते तत् सूत्रभेदः भवति। तस्मिन् विषये भाष्यकारः उपादे नासौ सूत्रभेदः सूत्रभेदं तम् उपाचरन्ति यत्र तदेव अन्यत् सूत्रं क्रियते भूयोगः। अर्थात् या आनुपूर्वी तत्र दत्ता वर्तते ताम् आनुपूर्वीं तत्र दूरीकृत्य अन्या आनुपूर्वी तस्य सूत्रस्य दीयते चेत् तदा तत्र सूत्रभेदः भवति। अथ च तत्र अधिकं योज्यते। यत्र तु अधिकं न योज्यते न च तत्र भिन्नतया तत्र सूत्रं क्रियते, तत्र सूत्रभेदः नास्ति। यद्धि तदेव उपसंहृत्य क्रियते न असौ सूत्रभेदः। अर्थात् या अनुपूर्वी तत्र दत्ता वर्तते सा अनुपूर्वी तया भिन्नतया तत्रैव युज्यते, तत्र सूत्रभेदत्वेन तस्य कथनं न भवितुमर्हति इति भगवता भाष्यकारेण उपसर्गात्तः इति सूत्रे प्रतिपादितम्।
तदेव स्मारयति अत्र नागेशभट्टः नासौ सूत्रभेद इत्यस्य दोषा इति शेषः। अत्र उच्चारसर्गति यद् भाष्यं वर्तते नासौ सूत्रभेद अर्थात् सूत्रभेदस्तु भवति किन्तु पारायणादौ अदृष्टहानि तेन सूत्रभेदेन न भवितुम् अर्हति तस्यैव सूत्रस्य भिन्नतया तत्र स्वीकारात् एवं तत्र दत्तं वर्तते। सति संभवे दृष्टद्वारैव अंगानाम् अदृष्टार्थत्वम् इत्यदाशयः। अर्थात् सति संभवे संभव स्यात् दृष्टद्वारैव अंगानाम् अदृष्टार्थत्वम् अपि वर्तते। अर्थात् एवमपि वर्तते तत्र नियमः संभवे दृष्टफलकत्वे अदृष्टफलकस्य कल्पनायाः अभावात् एवमपि वर्तते यः अन्यायत्वात् इत्यपि उक्तं वर्तते। अतः अत्र सूत्रभेदः नास्ति इति दोषाय नास्ति इति वक्तुं शक्यते। अतएव तत्र ज्ञापक पर सकलभाष्योच्छेदो न एवं रूपेण तत्र समाहितं। तत्र उच्यते योग विभाग नियम ज्ञापकाश्रयणेति गौरवात्। एवं रीत्या अनुनाश्रय दोषस्य परिहारोऽपि भवति। फलग्रहणस्य तत्र अभावात् लाघवोऽपि वर्तते। किन्तु किमस्ति अत्र पूर्वं तु सूत्रत्रयस्य परिकल्पनं तेषां भिन्नतया अर्थस्य परिकल्पनम् अनन्तरम् अनुनासिक इत्यत्र नियमपरिकल्पनम् एवं रीत्या यादृशं ज्ञानकृत गौरवं भवति तदपि दोषकरं वर्तते। यतो हि एवं भूता काचन राज्याज्ञा नास्ति यत् उच्चारणकृतम् एव गौरवं भवति तत्र विचारकृतं गौरवं न भवति एवं नास्ति। यतः तदेव भाष्यकार तत्र नागेशभट्टः प्रतिपादयति नहि वर्णाभिव्यक्तिजनक कंठताल्वाद्यभिघात गौरवम् एव आदर्तव्यं न तु ज्ञान जनक मनोव्यापार गौरवम् इति राजाज्ञास्ति। तो ज्ञान जनक मनोव्यापार गौरवम् नादर्तव्यम् वर्णाभिव्यक्ति जनक कंठताल्वाद्यभिघात गौरवमेव आदर्तव्यम् एतस्मिन् विषये काचन राजाज्ञा नास्ति। अर्थात् ज्ञानकृत गौरवमपि गौरवं भवति। फलतः तदपेक्षया सूत्रत्रयस्य परिकल्पनापेक्षया केवलम् एकस्य सूत्रस्य आवृत्त्यैव तत्र अनुन्यासदोषादिवारणम् उचितं वर्तते इति समर्थितवान्। एवं रीत्या एतस्य समाधानं जातम्। अपरं समाधानम् अत्र पुनः अपि कृतं वर्तते। अत्र यतो हि मुख्यं कारणं किमस्ति यत् आदिरन्तेन सहेता इति सूत्रे यत् इत् पदं वर्तते तस्य ज्ञानाभावात् तेन हल प्रत्याहारस्य न भवति इति कृत्वा तत्र न्यूनाश्रयदोषस्य आपत्तिः जायते। किन्तु अत्र सहेता पदं चेत् भिन्नतया व्याख्यायते तदा आदिरन्तेन सहेता इति सूत्रस्य वाक्यार्थो भवति। फलतः तत्र अनुन्यासदोषस्य आपत्तिर्नायाति। तर्हि कीदृशं व्याख्यानं सहेता इति पदस्य करणीयम् एतस्मिन् विषये चिन्तयति नागेशभट्टः। न च सः आसमन्तात् एति गच्छति इति सहेता मध्यमो वर्णः एवं रूपेण एतस्य व्याख्यानं क्रियते। तदा तत्र सहेता इति पदस्य ज्ञानस्य सत्त्वात् वाक्यार्थबोधः भवति तेन हल प्रत्याहारसिद्धिर्जायते। अतः न कश्चन दोषः इति वदति। अतो नानुनाश्रयः इति वाच्यम्। अत्र उच्यते अत्र सहेता इत्यत्र एति इत्यत्र पदस्य ग्रहणं कथं भवता क्रियते। तत्र उच्यते अत्र कटि इत्यत्र यः इत्यस्य प्रश्लेषः अथवा बि इत्यत्र यः इ इत्यस्य प्रश्लेषः अथवा इङ्गतौ धातुः यः वर्तते तस्य इङ्गत इति धातुः यः वर्तते तत्र एतेषामेव धातूनां ग्रहणं विधा एव एति गच्छति इति एव रूपेण विचारः भवता दीयते। किन्तु एतस्य ज्ञानं भगवतः भाष्यकारस्य नास्ति इति वक्तुं शक्यते। तस्य लक्ष्यैकचक्षुष्कत्वात्। फलतः अनेन
अनुनाश्रयः दोषः तत्र प्रदर्शितः भगवता भाष्यकारेण तस्य समाधानमपि दत्तं तया रीत्या इत्थं विचार्यते यत् अनुनाश्रय तत्परिहारादीन वदता भाष्यकारेण कटि वि इत्यत्र प्रश्लिष्टात् इंगतौ इत्यतश्च सह आंग पूर्वात् त्रिज भाव बोधनात् अतः एतेभ्यः धातुभ्यः त्रिच प्रत्ययस्य विधानं न भवति फलतः सहेता इति पदस्य ज्ञानं न भवितुमर्हेत् तदर्थम् अत्र आवृत्तिरेव लघीयसी वर्तते किंच योग मर्यादया तत उक्तार्थालाभः एति गच्छति इति एवं रूपेण तत्र योग मर्यादयापि तत्र तादृश ज्ञानस्य लाभः न कर्तुं शक्यते पूर्वं तत्र अयं दोषः अपरोपि दोषः वर्तते असमन्तात् एति अत्र असमन्तात् इत्यस्य कः अर्थः अत्र सम्भवति तस्य तु अनर्थकता एव अत्र सिद्ध्यति फलतः असमन्तात् इत्यनर्थत्वं व्यर्थत्वं च चेदुच्यते इत पदस्य तस्मिन् अर्थे तत्र रूढिः वर्तते रूढ्यैव तस्य अर्थस्य लाभात् तदर्थमत्र हलन्त्यं सूत्रस्य विषये तत्र चिन्तनं नास्ति फलतः अत्र आदिनन्तेन सहेता सूत्रस्य वाक्यार्थबोधः स्यात् इति वक्तुं शक्यते तदपि उचितं नास्ति कथं रूढौ तु न मानम् अतः सूत्रावृत्त्या तं परिहरति अतः सूत्रावृत्तिरेव लघीयसी एतस्मिन् विषये विद्यते एवं रूपेण तत्र समाहितं नागेशभट्टेन यत् सूत्रात् अनेन ज्ञायते यत् नागेशभट्टेनापि सूत्रावृत्तिरेव स्वीकृता यद्यपि उद्योतग्रन्थे तन्त्रेणैव तत्र समाधानं दत्तं येन तथा कथितं पूर्वम् एकशेषस्य तत्र शास्त्रीय एकशेषस्य असविवक्षायाम् असम्भवात् एकशेषशब्दः तन्त्रपरः इति तथा अनेन वाक्येन तत्र समाहितः किन्तु इतो हि भट्टोजीक्षितेन सूत्रावृत्तिरेव स्वीकृता वर्तते तस्मात् हेतोः तद्व्याख्यात्र नागेशेन लघुशब्देन्दुशेखरे वा तत्र सूत्रावृत्तिरेव स्वीकृता वर्तते उभयत्र अत्र भाष्येऽपि अन्योनाश्रयम् आशंक हलन्त्यम् इति संज्ञं भवति लकारश्चेत् भवति इति वक्तव्यम् इत्युक्त्वा एकदेश निर्देशाद्वा सिद्धं हल च हल हलन्त्यम् इत्युक्तं तस्य अयं भावः कृतैकशेषेण हलपदेन संबंध सामान्य षष्ठ्या समासः अन्त्यशब्दस्य द्वन्द्वान्ते श्रूयमाणस्य इव उभयत्र अन्वयः एवं च हल सूत्रान्त्यं हल रूपान्त्यं च इति बोधः अन्त्ये राहो शिरः इति वत्षष्ठी अत्र उच्चारयितुः एकशेष निर्देशा बोधस्तु आवृत्त्या बोधः असमीपो लकारः इति हल रूपान्त्यं चेत् कैटोक्त व्याख्यायां तु हल इति संज्ञं भवति हलन्त्यं चेत् इति वदेत्यूह्यम् अत्र सर्वोऽपि भाष्यग्रन्थः अत्र समासेन नागेशभट्टेन गृहीतः वर्तते एवमेव तत्र भाष्यानुनाश्रयदोष आशंका कृता हलन्त्यमित्यत्र हलन्त्यम् इति संज्ञं भवति लकारश्चेति इति वक्तव्यम् इति उक्तं वर्तते अनन्तरम् एतस्य व्याख्यानं यथा हल च ल च एव रूपेण समारब्धमादाय हल इति लकारस्य योगात् लोपस्य या चर्चा पूर्वं कृता तस्य खण्डनमपि विहितं तस्य कृता वर्तते नागेशभट्टेनापि सः विचारः खण्डितः यतो हि सः विचारः न केवलं नागेशेन अपि तु भट्टोजीक्षितेनापि खण्डितः तथा दर्शितः एव सः विचारः अनन्तरम् एकशेष निर्देशाद्वा इत्यतः हल च इति हलन्त्यम् इत्युक्तं भगवता भाष्यकारेण तस्य कः भावः तं भावम् अत्र प्रदर्शयति नागेशभट्टः हल च इति हल एवं अत्र एकशेषः भवति हलन्त्यम् इति
अत्र सूत्रं भवति हलन्त्यमिति। हलः अन्त्यं हलन्त्यम्। अत्र एकशेषेण हलद्वयं भवति। एकः हल् पदार्थः, द्वितीयः हल् पदार्थः, उभयत्र षष्ठी। हलः अन्त्यं, हलः अन्त्यं। तत्र अन्त्यस्य उभयत्र तत्र सम्बन्धः कथं भवति? द्वन्द्वान्त्यज श्रूयमाणं पदं प्रत्येकं सम्बध्यति इति नियमात् अत्र द्वन्द्वापवादत्वेनैव एकशेषः क्रियते इति कृत्वा अत्र अन्त्यपदस्य तत्र हल द्वयेपि तत्र सम्बन्धः भवति, तेन हलः अन्त्यं हलन्त्यं। किन्तु अत्र एकः दोषः भवति यत् हलन्त्यम् इति स्यात् इत्यर्थः यः भवति, तर्हि हल रूपम् एव अन्त्यं तत्र गृह्यते, परन्तु अत्र षष्ठी समासः कथं स्यात्? यत्र हल् सूत्रस्य ग्रहणं, तर्हि हस्य हल् इति सूत्रस्य अवयवः यः अन्त्यः लकारः तस्य संज्ञा भवति इत्यर्थः भवितुं शक्नोति। किन्तु हल् रूपान्त्यम् इति यत् अयम् अर्थः तत्र सूत्रस्य वर्तते, तत्र हलः अन्त्यम् इत्यत्र षष्ठी समासस्य व्यवस्था कथं भवितुमर्हति इति प्रश्नः उदेति। तस्य विषये समादधाति अत्र नागेशभट्टः अन्ते राहो शिरः इतिवत् षष्ठी। यथा राहुः शिररूपः वर्तते, तथापि राहो शिरः इति व्यवहारः भवति, तथैव अत्रापि यद्यपि अन्त्यं हल् रूपमेव, तथापि हलः अन्त्यम् इति तत्र समासः तथा क्रियते। एवं रूपेण तत्र समाधानं तत्र दत्तम्। अन्ते राहो शिरः इतिवत् षष्ठी। अत्र उच्चारयितुः एकशेष निर्देशः, अत्र एकशेष निर्देशः उच्चारयितुः वर्तते, बोद्धुः नास्ति। बोद्धः तत्र आवृत्त्यैव बोधं करोति, बोद्धुस्तु आवृत्त्या बोधः। अत्र ह समीपो लकारः इत् हल रूपान्त्यं च इत् यत् कयोटोक्त व्याख्यायां तु हल इति संज्ञं भवति, हलन्त्यं चेत् इति तत्र तस्य व्याख्यानं करणीयम्। अर्थात् ह समीपवर्ती लकारः इति संज्ञा भवति इति व्याख्यानं न करणीयम्, अपितु हल् यत् सूत्रं तत् तस्य अवयवः अन्त्यः लकारः इति संज्ञं भवति। हल रूपं च यत् अन्त्यं तत् इति संज्ञकं भवति, रूपेण तादृशः अर्थः करणीयः। इत्थं तत्र विचारः आगतः, अग्रेपि विचारः वर्तते। तस्य विषये श्वः वयं तत्र एतस्य चिन्तनं कर्ता स्मः। अधुना अद्यैव विरम्यते, अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।